सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता। नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता।
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै नमस्तस्यै
नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ
या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण
पुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता
नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शैलपुत्रीरूपेण संस्थिता नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। ॐ